ॐ प्रमथाधिपाय नमः। ॐ मृत्युञ्जयाय नमः। ॐ सूक्ष्मतनवे नमः। ॐ जगद्व्यापिने नमः। ॐ जगद्गुरुवे नमः। ॐ व्योमकेशाय नमः। ॐ महासेनाय नमः। ॐ जनकाय नमः। ॐ चारुविक्रमाय नमः। आय नमः। ॐ पशुपतये नमः। ॐ देवाय नमः। ॐ अव्ययाय नमः। ॐ हरये नमः। ॐ पुष्पदन्तविदे नमः। ॐ भगनेत्रविदे नमः। ॐ अपवर्गप्रदाय नमः। ॐ अव्यग्राय नमः। ॐ अव्यक्ताय नमः। ॐ अनन्ताय नमः। ॐ दक्षाधरहराय नमः। ॐ सहस्रख्याय नमः। ॐ तारकाय नमः। ॐ हराय नमः। ॐ सहस्रपदे नमः। ॐ श्री परमेश्वराय नमः। ॐ सदाशिवाय नमो नमः। इति अष्टोत्तरशतनाम तिरुपूजा विनियोगः। यजमानस्य सकलरिष्टकर्णाटकसुवर्गफलप्राप्त्यर्थे उत्तरोत्तरोन्नति सकाशे श्री श्री विश्वेश्वरपीठे अद्य दिवसे जलशयिकर्मणे विनियोगः।